हृदयं मयि अहमृते अमृतं ब्रह्मणि आपो मे रेतसि श्रिताः रेतो हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि पृथिवी मे शरीरे श्रिता शरीरगं हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि ओषधि वनस्पतयो मे लोमजुश्रिताः लोमानि हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि इन्द्र मे बले श्रितः बलगं हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि पर्जन्य मे मूर्ध्नि श्रितः मूर्धा हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि ईशानो मे मन्यो श्रितः मन्युर्हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि आत्मा आत्मनि श्रितः आत्मा हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि पुनर्म आत्मा पुनरायुरागात् पुनः प्राणः पुनराकूतमागात् वैश्वानरो रश्मिभिर्वावृधानः अन्तस्तिष्ठत्वमृतस्य गोपाः संसृष्टं धनं धनं संसृष्टं संसृष्टं धनमुभयमुभयं धनं संसृष्टं संसृष्टं धनमुभयम् धनसृष्टमिति संसृष्टं धनमुभयमुभयं धनं धनमुभयं समाकृतं समाकृतमुभयं धनं धनमुभयं समाकृतम् उभयं समाकृतं समाकृतमुभयमुभयं समाकृतमस्मभ्यमस्मभ्यं समाकृतमुभयमुभयं समाकृतमस्मभ्यं समाकृतमस्मभ्यमस्मभ्यं समाकृतं समाकृतमस्मभ्यं दत्तां दत्तामस्मभ्यं समाकृतं समाकृतमस्मभ्यं दत्तां समाकृतमिति सम् आकृतम् अस्मभ्यं दत्तां दत्तामस्मभ्यमस्मभ्यं दत्तां वरुणो वरुणो दत्तामस्मभ्यमस्मभ्यं दत्तां वरुणः दत्तां वरुणो वरुणो दत्तां दत्तां वरुणश्च च वरुणो दत्तां दत्तां वरुणश्च वरुणश्च च वरुणो वरुणश्च मन्युर्मन्युश्च वरुणो वरुणश्च मन्युः च मन्युर्मन्युश्च च मन्युः मन्युरिति मन्युः भियं दधाना दधाना भियं भियं दधाना हृदयेषु हृदयेषु दधाना भियं भियं दधाना हृदयेषु
हृदयेषु शत्रावश्शत्रावो हृदयेषु तथा हृदयेषु शत्रावः हृदयेषु शत्रावश्शत्रावो हृदयेषु शत्रावः पराजितासः पराजिताशः शत्रावो हृदयेषु शत्रावः पराजितासः शत्रावः पराजितासः पराजितासः शत्रावश्शत्रावः पराजितासो अपापराजितासः शत्रावश्शत्रावः पराजितासो अपराजितासो अपापराजितासः पराजितासो अपनिन्यपराजितासः पराजितासो अपनि पराजितास इति पराजितासः अपनिन्यपापनिलायन्तान्लयन्तान्यपापनिलायन्तान्निलायन्तान्लयन्तान्निलायन्तामिति लयन्तां श्रियमेवावरुन्धे शीते वाते पुनर्निवेद्याः क्षेमो वीराष्ट्रस्य शीतो वातः क्षेममेवावरुन्धे फाल्गुणे मासि पूर्णायाम् उत्तरक्षेन्दुवासरे गोविन्दराजो भगवान् प्रादुराशीर्महामुने श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। హరి విరహితములు అవి కొన్నాళ్ళకు విరసంబులు మరి విఫలములు హరి విరహితములు అవి కొన్నాళ్ళకు విరసంబులు మరి విఫలములు జయమణి చూతుని
ప్రాణమూల ఎంత వెదగినా శ్రీపతి దాసులు చెడరన్
सदा वेंकटेशं स्मरामि स्मरामि हरे वेंकटेश प्रसीद प्रसीद प्रियं वेंकटेश प्रयच्छ प्रयच्छ।